ఈ పీజీ పాఠశాలాयै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गांधी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति। परिभाषेन्दुशेखरे अकृतव्यूहाः पाणिनीयाः इति परिभाषाम् आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः समर्थग्रहणस्य प्रयोजनान्तरप्रदर्शनं, वसुसंप्रसारणम् अद्विदौ सिद्धं वक्तव्यम् इति वार्तिकाशयवर्णनं, चौ प्रत्यङ्गस्य प्रतिषेधो वक्तव्यः इति वार्तिकाशयवर्णनं, छोस्सूडनुनासिके च इति सूत्रभाष्य आशयवर्णनं, परिभाषायाः अस्याः अंगीकारे भाष्यविरोधप्रदर्शनं, भाष्ये अस्याः अनाश्रयणम् इति वर्णनं, लक्ष्यानुसारेण पदवाक्यसंस्कारपक्षव्यवस्था शास्त्रे स्वीक्रियते इति एते विचाराः अत्र प्रस्तूयन्ते। गतपाठे अकृतव्यूहाः पाणिनीयाः इति परिभाषायाः अर्थविषये कैयटाशयः निरूपितः। कैयटाशयरीत्या अकृतव्यूहाः पाणिनीयाः इत्यस्य अर्थः निमित्तापाये नैमित्तिकस्याप्यपायः इति ग्रन्थकारेण निरूपितम्। निमित्तापाये नैमित्तिकस्याप्यपायः इति अर्थस्वीकृतौ लोकन्यायस्यापि तत्र कश्चन सम्बन्धः अस्ति इत्यपि निरूपितम्। समर्थग्रहणस्य अकृतव्यूहाः पाणिनीयाः इति परिभाषा, समर्थग्रहणम् अकृतव्यूहाः पाणिनीयाः इति परिभाषां ज्ञापयति इति कैयटाशयः अपि तत्र प्रदर्शितः। तदनन्तरं वस्तुतः कैयटोक्तार्थ एव योग्यः अस्ति दीक्षितार्थ अपेक्षया इति ग्रन्थकारः अभिप्रैति। तत्र कारणं दीक्षितमतरीत्या भाविनि निमित्तविनाशे इत्यस्य अध्याहारं कृत्वा अर्थवर्णनं कृतमस्ति। स च अर्थः सुतरां लोकशास्त्रविरुद्धमस्ति इति निरूप्य कैयटोक्तार्थे किञ्चित् व्यवहारः समीपे अस्ति इति ग्रन्थकारेण निरूपितं। निरूप्य वस्तुतः एषा परिभाषा भाष्यसम्मता नास्ति। अत एव भाष्यकारेण वैक्षमाणिः इति असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः उदाहरणत्वेन प्रदर्शितं। यदि एषा स्यात् तदानीम् अस्याः परिभाषायाः उदाहरणत्वेन तत् भाष्यकारः प्रदर्शयेत्। तथा अकरणेन एषा भाष्य असम्मता इति पूर्वस्मिन् पाठे निरूपितमस्ति। सम्प्रति अस्मिन् पाठे अत्र नागेशस्य आशयः, अनन्तरं भाष्ये एषा नास्ति इत्यत्र याः युक्तयः ताः युक्तयः अत्र प्रदर्श्यन्ते। समर्थग्रहणस्य कैयटेन प्रयोजनं प्रदर्शितं। यद्यपि पूर्वं कैयटेन समर्थग्रहणस्य वैयर्थ्यम् उक्त्वा ज्ञापकत्वं प्रदर्शितं, परन्तु अन्यत्र गत्वा कैयटः समर्थग्रहणस्य
प्रयोजनं प्रदर्शितवान्। तत् किञ्चित् वयं परिशीलयामः। समर्थानां प्रथमाद्वा इति सूत्रे कैयटे सूत्थितः सूत्थितिः इत्यत्र पदस्य विभज्यान्वाख्यानपक्षे सु उत्थिता अस् इ सु उत्थिता इति षष्ट्यन्तात् तत्र ई प्रत्यये सति सु उत्थिता अस् इ इति स्थिते वारणादाङ्गं बलीयः इति परिभाषया अत्र वृद्धिः प्राप्नोति। तत्र सवर्णदीर्घः प्राप्नोति, अचोयणिति इत्यनेन वृद्धिः प्राप्नोति। सवर्णदीर्घकार्यं वारणकार्यं भवति, वृद्धिः आङ्गकार्यं भवति। अतः इदानीं वृद्धेः आङ्गकार्यस्य वृद्धेः बलवत्वात् अत्र वृद्धिः प्राप्नोति। तद्वारणाय समर्थग्रहणम् इति कैयटः अवदत्। तस्य अयमाशयः सु उत्थिता अस् इ इति स्थिते सवर्णदीर्घः प्राप्नोति, तद्धितेष्वचामादेः इत्यनेन आदिवृद्धिश्च प्राप्नोति। तदानीं सवर्णदीर्घः वारणकार्यं भवति, आदिवृद्धिः आङ्गकार्यं भवति। अतः वारणादाङ्गं बलीयः इति परिभाषया वृद्धेः प्राबल्यबोधनेन वृद्धिः प्राप्नोति। समर्थग्रहणेन इदानीं कृतसन्धिकार्येभ्य एव तद्धितोत्पत्तिः इति कथनात् वारणपरिभाषां बाधित्वा अत्र सवर्णदीर्घः प्रवर्तते। एवं समर्थग्रहणस्य वारणपरिभाषा बाधकत्वं प्रयोजनत्वेन अस्ति। अतः समर्थग्रहणं चरितार्थम् इति समर्थग्रहणस्य चारितार्थ्यं प्रदर्शितम्। अनेन कैयटवचनेन समर्थग्रहणस्य चारितार्थ्यमस्ति खलु। इदानीं समर्थग्रहणस्य वैर्ध्यम् उक्त्वा परिभाषाज्ञापकत्वम् अन्यत्र कैयटः कथं वदति। अतः कैयटस्य स्वग्रन्थविरोधोऽपि अस्ति। अतः पूर्वोक्तकैयटग्रन्थः अयुक्तः इति। तर्हि पूर्वोक्तकैयटग्रन्थ एव अयुक्तः, अयञ्च ग्रन्थः युक्तः इति कथम् इति चेत् अग्रे निरूप्यते। समर्थग्रहणस्य चारितार्थ्यप्रदर्शनमेव भाष्यकारस्यापि अभिमतम् इत्यत्र एकं भाष्यं प्रदर्श्यते। वसुसम्प्रसारणम् अद्विधौ सिद्धं वक्तव्यम् इति वार्तिककारेण उक्तम्। तद्वार्तिकविषये किञ्चित् वयं परिशीलयामः। अकृतयोः पाणिनीयाः इति परिभाषा नास्ति इत्यत्र इदं भाष्यं प्रमाणम्। तत्र हि पपुषः इत्यत्र इति रूपसिद्धिः प्रयोजनत्वेन प्रदर्शितम्। प्रयोजनत्वेन नाम वसुसम्प्रसारणम् अद्विधौ सिद्धं वक्तव्यम् इति वार्तिकप्रयोजनत्वेन। तत्र पाधातोः छन्दसि लिटु इत्यनेन लिट् स्थाने लिटः कानज्वा क्वसुश्च इति प्रत्ययद्वयं विहितं। तत्र प्रकृते क्वसु प्रत्यये लिटः स्थाने पा वस् इति स्थिते इदानीं लिट् स्थाने अयं क्वसु प्रत्ययः कृतः खलु। अतः लिट् परकत्वात् लिटिदादोरणभ्यासस्य इत्यनेन धातोः द्वित्वं, द्वित्वे पापा वस्। इदानीम् अभ्यासस्य ह्रस्वे पपा वस् पदस्य विभज्यान्वाख्यानपक्षः अत्र स्वीकर्तव्यः। अतः द्वितीया बहुवचने शस् प्रत्यये शकारस्य लसक्वदद्धिते इत्यनेन इत्संज्ञायां पपा वस् अस् इति स्थिते इदानीं शसन्निमित्तीकृत्य वसोः सम्प्रसारणम् इत्यनेन वकारस्य उकारे सम्प्रसारणम् उकारे सति तदनन्तरं सम्प्रसारणाच्च इत्यनेन पूर्वरूपे पपा उस् अस् इति जाते
आतोलोपैटि च इत्यनेन आकारलोपः इदानीम् अत्र कर्तव्यः। आतोलोपैटि च इत्यनेन आकारलोपः अत्र प्राप्नोति। अजाद्योः आर्धधातुकयोः ङिदिट्योः परयोः आतोलोपः स्यात् इति आतोलोपैटि च इति सूत्रस्य अर्थः। प्रकृते अत्र वसः आर्धातुकसंज्ञा अस्ति, तत्रैव इदानीं बकारस्य सम्प्रसारणम् उकारः कृतः खलु, अतः अजादि आर्धधातुकपरकत्वात् आकारलोपः प्राप्नोति। परन्तु आकारलोपे कर्तव्ये आभीयस्य सम्प्रसारणस्य असिद्धत्वात् अत्र आतोलोपः न प्राप्नोति इति आशङ्कां कृत्वा तत्र आकारलोपसिद्ध्यर्थम् इदं वार्तिकम् आरब्धं। वसु सम्प्रसारणम् अद्विदौ सिद्धं वक्तव्यम् इति। वार्तिकस्य अयम् आशयः। अज्निमित्तकविधौ नाम आतोलोपविधौ वसोः सम्प्रसारणम् इति सम्प्रसारणं यत् सम्प्रसारणं तच्च सम्प्रसारणम् असिद्धं न भवति इति। असिद्धत्वाभावे सति अजादि आर्धधातुकपरकत्वात् अत्र सम्प्रसारणं भवति। तदर्थम् इदं वचनम् आरब्धम्। पदस्य विभज्यान्वाख्याने पपा बस् अस् इति स्थिते आर्धधातुकस्येड्बलादेः इत्यनेन इडागमः प्राप्नोति। बसोः सम्प्रसारणम् इत्यनेन सम्प्रसारणं प्राप्नोति। तदानीम् आर्धातुकस्येड्बलादेः इत्यपेक्षया बसोः सम्प्रसारणम् इति सम्प्रसारणं प्रतिपदविधिः भवति। प्रतिपदविधिर्नाम तत्तत् पदमुच्चार्य यत्र कार्यं विधीयते तत्कार्यं प्रतिपदविधिकार्यं भवति। अतः प्रतिपदविधित्वात् पूर्वं वसोः सम्प्रसारणम् इत्यनेन सम्प्रसारणे सति पपा सम्प्रसारणाच्च इत्यनेन पूर्वरूपे पपा उस् अस् इति भवति। इदानीं बलादित्वं नास्ति, अतः इटः अप्राप्तौ। इट् न भवति चेत् तदानीम् इण्निमित्तक आतोलोप अप्राप्त्य इण्निमित्तक आतोलोपस्य प्राप्तिः उभयथा अस्ति। अजादि आर्धधातुकपरकत्वे भवति, कित् ङित् इट् एतत्परकत्वेपि अत्र आतोलोपः इत्यनेन आकारलोपः भवति। अतः इदानीम् इण्निमित्तक आतोलोपस्य अत्र प्राप्तिः नास्ति, उस्निमित्तक एव आतोलोपः इति कर्तव्यः इति भाष्यकारस्य आशयः। यदि परिभाषा एषा परिभाषायां सत्याम् अन्तरङ्गत्वात् इति इदानीम् आकृतयोः पाणिनीयाः इति परिभाषा अस्ति चेत् तदानीं परिभाषायां सत्याम् अन्तरङ्गत्वात् इडागमेपि इण्निमित्तक एव आतोलोपे इण्निमित्तकत्वेनैव आतोलोपः भवति। अन्तरङ्गत्वात् इडागमे इण्निमित्तक एव आतोलोपे तत्र लोप अनुपपत्तिरूपशङ्कैव नास्ति। तादृश्याः शङ्कायाः अभावेन वार्तिकस्य उत्थितिरेव न स्यात्। अतः अनेन वार्तिकेन ज्ञायते एषा परिभाषा नास्ति इति। अतः अनेन भाष्येण अस्याः परिभाषायाः अभाव एव बोध्यते इति। तदनन्तरम् अन्यदपि एकं वार्तिकम् अस्याः परिभाषायाः अभावे प्रमाणं भवति इति ग्रन्थकारः प्रदर्शयति। चौ प्रत्यङ्गस्य प्रतिषेधो वक्तव्यः इति वार्तिकम्। अस्य वचनस्य उदाहरणत्वेन प्रतीचः इति रूपं प्रदर्श्यते। तद्रूपं कथं भवति इति
परिशीलयामः। प्रतिपूर्वकात् अंचुधातोः ऋत्विग् ददृक् स्रग्दि गुंषि गञ्च युजिक्री चांच इत्यनेन क्विन् प्रत्ययः कृत् प्रत्ययः। अयञ्च क्विन् प्रत्ययः सर्वलोपी ककारस्य लशक्वदधिते इत्यनेन नित्संज्ञा, इकारस्य उपदेशे जनुनासिकी इति इत्यनेन नित्संज्ञा, नकारस्य हलन्त्यम् इत्यनेन नित्संज्ञा, अकारस्य वकारस्य वेरप्रोक्तस्य इत्यनेन इत्संज्ञा, सर्वलोपी प्रत्ययः। कृदन्तत्वेन प्रातिपदिकसंज्ञायां द्वितीया बहुवचने शेस् प्रत्यये प्रति अच् अस् इति स्थिते अत्रापि पदस्य विभज्यान्वाख्यानपक्षे एव स्वीकर्तव्यः। तदानीं प्रति अच् अस् इत्यवस्थायाम् अचः इति सूत्रेण धातोः अकारस्य लोपः भवति। लुप्तनकारस्य अंचतेः भस्य अकारस्य लोपः स्यात् इत्यनेन शशि सति यचिभम् इत्यनेन भसंज्ञा अस्ति, भसंज्ञायाः सत्वात् धातौ विद्यमानः यः अकारः अस्ति तस्य अकारस्य लोपः। वस्तुतः अंचु धातुः खलु यदा क्विन् प्रत्ययः कृतः तदानीं क्विन् प्रत्ययं निमित्तीकृत्य अनिदितां हलौपधायाः किङिति इत्यनेन न लोपः भवति। तथा चेत् प्रति अच् अस् इति भवति। तदा अचः इति सूत्रेण लुप्तनकारस्य अंचतेः भस्य अकारस्य लोपः स्यात् इत्यनेन अकारस्य लोपः। लोपे सति प्रति चु अस् इत्यस्ति। इदानीं चौ इच्छि इति सूत्रेण लुप्तनकार अकार अंचते परौ उपसर्गस्य दीर्घः भवति इत्यनेन उपसर्ग अणः उपसर्गस्य दीर्घः भवति इति उपसर्गे विद्यमानस्य इकारस्य दीर्घे सति प्रतीच अस् मेलने प्रतीचस् ऋत्वे विसर्गे प्रतीचः इति रूपं भवति। अत्र प्रति अच् अस् इत्यवस्थायाम् अन्तरङ्गत्वात् यणादेशः प्राप्नोति इको एणचि इत्यनेन। तद्वारणार्थं चौ प्रत्यङ्गस्य प्रतिषेधः इति पूर्वोक्तं वार्तिकम् आरब्धम्। वार्तिकस्य अयमर्थः चौ प्रत्यङ्गस्य अन्तरङ्गस्य प्रतिषेधः वक्तव्यः। चौ प्रत्यङ्गं नाम अन्तरङ्गम् इत्यर्थः। अन्तरङ्गस्य प्रतिषेधः वक्तव्यः इति। प्रकृते प्रति अच् अस् इत्यवस्थायाम् अन्तरङ्गत्वात् यणादेशः प्राप्नोति। स च यणादेशः अनेन वार्तिकेन निषिध्यते। तदर्थम् इदं वार्तिकम् आरब्धम्। इदानीं यदि अकृतयोः परिभाषा स्यात् तदा वार्तिकस्य अस्य अवसरः नास्ति। कारणं प्रति अच् अस् इत्यवस्थायां तत्र इको एणचि इत्यनेन यणादेशे प्राप्ते यणादेशवारणार्थम् इदं वार्तिकम् आरब्धम्। तत्र यणादेशः अत्र न भवत्येव। कथमिति चेत् अग्रिमे अत्र अचः इत्यनेन अकारस्य लोपः लोपे सति यणादेशस्य निमित्तं नश्यति। अतः यणादेश एव न प्रवर्तते। अकृतयोः पाणिनीयाः। अतः यणादेश एव अत्र न भवति। यदि कैयटरीत्या अत्र यणादेशः कृतश्चेदपि तदनन्तरं निमित्तविनाशे निमित्तापाये नैमित्तिकस्याप्यपायः इत्यनेन अस्यापि नाशः भवत्येव। अतः अचः इति सूत्रेण अकारलोपे सति अन्तरङ्गयणादेशनिमित्तस्य विनाशात् यणादेशवारणं सिद्ध्यत्येव। एवं सिद्धे वार्तिकस्य अवसर एव नास्ति। अनेन ज्ञायते इयं परिभाषा नास्ति इति।
यद्येषा परिभाषा स्यात् तदा भाष्यकारेण तद्वार्तिकं प्रत्याख्यातं स्यात्। यदि कथंचित् वार्तिककारेण वार्तिकं प्रणीतं तदानीं भाष्यकारः अस्य वार्तिकस्य अनया परिभाषया प्रत्याख्यानम् अकरिष्यत्, परन्तु भाष्यकारेण तथा न कृतम्। अतः एषा परिभाषा भाष्यसम्मता नास्ति। भाष्यकाराणां वार्तिककाराणां वा दृष्टिपथे एषा परिभाषा नास्त्येव इति ज्ञायते। ततः परं श्वोषूडनुनासिके च इति सूत्रभाष्य परिशीलनेनापि ज्ञायते एषा परिभाषा नास्ति इति। छोस्सूडनुनासिके च इति सूत्रभाष्यम् एवमस्ति। तत्र हि प्रश्नः पृष्ट इत्यादौ अवश्यमत्र तुगभावार्थो यत्नः कार्यः अन्तरङ्गत्वाद्धितुक् प्राप्नोति इत्युक्तम्। तेषाम् अयमाशयः। प्रच्छधातुः गणे पठितः, तस्य यज याचयत विच प्रचरक्षो नङ् इत्यनेन नङ् प्रत्ययः। नङ् प्रत्यये प्रच् न इति स्थिते छे च इत्यनेन ह्रस्वस्य छे परे तुगागमः स्यात् इत्यनेन तुगागमः छकारस्य प्राप्नोति। तदानीं तुगागमे सति प्रत् छु न इति जाते इदानीं छकारे परे तकारस्य श्चुत्वे प्रच्छ न इति जाते श्वोषूडनुनासिके च इत्यनेन सतुक्कस्य छस्य वस्य च क्रमात् शा ऊठ् एतावादेशौ स्तः अनुनासिके कौ झलादौ च ज्ञिति इति इत्यर्थकेन छोस्सूडनुनासिके च इति सूत्रेण अत्र स्तुग्विशिष्टस्य शादेशे प्रश्नः इति रूपं भवति। एवमेव विश्नः इत्यत्रापि विच् धातोः एवमेव तुगा नङ् प्रत्यये तुगागमे तदनन्तरं श्चुत्वे तुग्विशिष्टस्य शादेशे विश्नः इति रूपं भवति। अत्र प्रच्छ न इति स्थिते तत्र तुगागमः प्राप्नोति, छोस्सूडनुनासिके च इति सूत्रेण शादेशः प्राप्नोति। तदानीं तुगागमः क्षमात्रापेक्षत्वेन अन्तरङ्गः भवति, शादेशस्तु बहिर्भूत प्रत्ययापेक्षत्वेन अनुनासिक प्रत्ययापेक्षत्वेन बहिरङ्गः भवति। अतः अन्तरङ्गत्वात् तुगागमे सति तुग्विशिष्टस्य शादेशार्थं सतुग्निर्देशः कृतः। यदि तदानीं सतुग्निर्देशः न अकृतयोः परिभाषा स्यात्, यदि अकृतयोः परिभाषा स्यात् तदा सतुग्निर्देशः नावश्यकः। कथम् इति परिशीलयामः। प्रच्छ न इत्यवस्थायां तुगागमः प्राप्नोति, शादेशश्च प्राप्नोति। तदानीं यदि तुगागमः भवति चेदपि इदानीं तुग्विशिष्टस्य तत्र प्रच्छ न इत्यवस्थायां तत्र तुगागमः प्राप्नोति, शादेशः प्राप्नोति। तदानीं तुग्विशिष्टस्य तुगागमः कृतः, तुग्विशिष्टस्य शादेशसम्पादनार्थं सतुग्निर्देशः कृतः। इदानीं मास्तु सतुग्निर्देशः, तदानीं अनया परिभाषया तत्र तुग्वारणं कर्तुं शक्यते। इदानीं भाविनी अत्र छोस्सूडनुनासिके च इत्यनेन छकारस्य
स्यादेशः क्रियते। भाविनि छकारस्य नाशः भवत्येव, अतः तत्प्रयुक्तं कार्यं तुगागमः न भवत्येव। अतः तुङ्निमित्तकस्य छकारस्य नाशे नैमित्तिकस्य तुकः अपि स्वयं निवृत्तिः सिद्ध्यत्येव, कदाचित् तुगागमः प्रवर्तते चेदपि। एवञ्च दीक्षितरीत्या तुगेव न भवति, कैयटरीत्या प्रवृत्तस्यापि तुकः निवृत्तिः भवति। एवञ्च तुगभावे सिद्धे अवश्यमत्र तुगभावार्थः यत्नः कार्यः इति भाष्यम् अनुपपन्नं स्यात् इति। अतः अनेन भाष्येण विज्ञायते एषा परिभाषा नास्ति इति। अत्र केचन एवं वदन्ति, अनेन भाष्येण अकृतयोः पाणिनीयाः इति परिभाषायाः अनित्यत्वं ज्ञाप्यते। अनित्यत्वात् अत्र तुगागमः प्राप्नोति, अतः तुग्विशिष्टस्य स्यादेशार्थं सतुग्रहणम्, अन्यथा सतुग्रहणं नास्ति चेत् तुकः श्रवणं स्यात्। अतः सतुग्निर्देशः एवं स्वांसे चरितार्थः इति कल्पयितुं शक्यते खलु इति चेत्, तथा सति भाष्यकारस्य अवश्यमत्र तुगभावार्थो यत्नः कार्यः इति वाक्ये अवश्यपदस्वारस्य भङ्गापत्तेः। अतः अनया परिभाषया तत्र अनित्यत्वं वक्तुं न शक्यते। अकृतयोः परिभाषा अत्र नास्ति इत्येव भाष्यकाराणाम् अभिप्रायः। अस्याः परिभाषायाः अङ्गीकारे इतोपि अत्र भाष्यविरोधः अस्ति इति प्रदर्श्यते। तत्र प्रत्ययोत्तरपदयोश्च इति सूत्रभाष्यविरोधः, अधो जग्दिर्लिप्तिकिति इति सूत्रभाष्यविरोधोऽपि अत्र प्रसज्यते। तथा हि उच्यते, त्वया कृतं त्वत्कृतम् इति रूपं भवति, मया कृतं मत्कृतम् इति रूपं भवति। अत्र युष्मद्दु टा कृता सु इति अलौकिकविग्रहवाक्यम्। अत्र इदानीं तृतीयासमासः कृतः। समासे सुपो धातुप्रातिपदिकयोः इत्यनेन सुपोः लुक्, लुकनन्तरं युष्मच्छब्दावयवस्य मपर्यन्तभागस्य युष्म इत्यस्य त्वा इत्यादेशः। त्वा इत्यादेशे त्वा अद् कृतम् इति स्थिते अतो गुणे इत्यनेन पररूपे त्वत्कृतम् इति रूपं भवति। इदानीं युष्मद् टा कृतासु इत्यवस्थायां तत्र त्वादेशः प्राप्नोति, लुक् च प्राप्नोति। अन्तरङ्गत्वात् पमावेकवचने इत्यनेन त्वादेशे त्वत्कृतम् इति रूपं सिद्ध्यत्येव। एवं सिद्धे प्रत्ययोत्तरपदयोश्च प्रत्यये उत्तरपदे च परतः युष्मदस्मदोहमपर्यन्तस्य त्वमौस्तः इत्यर्थबोधकं प्रत्ययोत्तरपदयोश्च इति सूत्रं व्यर्थं। तत्सूत्रं व्यर्थीभूय अन्तरङ्गानविदीन् बहिरङ्गो लुग्बाधते इति परिभाषां ज्ञापयति इति भाष्ये उक्तं। ज्ञापितायां तु अस्यां परिभाषायाम् अन्तरङ्गे त्वमावेकवचने इति एकवचनप्रत्ययनिमित्तके त्वादेशे कर्तव्ये तं बाधित्वा बहिरङ्गस्य सुपोधातुप्रातिपदिकयोः इति लुकः प्राबल्यबोधनेन लुक् प्रवृत्त्या लुकि सति प्रत्ययलक्षणं न भवति, नलमुताङ्गस्य इति निषेधात्। अतः प्रत्ययलक्षण अप्रवृत्त्या त्वमावेकवचने इत्यनेन त्वादेशः
न प्राप्नोति विभक्तिपरकत्वाभावात् तत्र त्वादेश संपादनार्थं प्रत्ययोत्तरपदयोश्च इति सूत्रं स्वांसे चरितार्थम् इति। लुकः बहिरंगत्वञ्च एवं वक्तव्यम्। लुकः बहिरंगत्वञ्च एवं वक्तव्यम्। पदद्वय संबंधी समासापेक्षितत्वेन त्वादेशस्य अंतरंगत्वं तु पूर्वपदमात्रापेक्षितत्वेन अतः इति वक्तव्यम्। अस्याः परिभाषायाः स्वीकारे सुपोधातुप्रातिपदिकयोः इति सामासिकलुकः त्वाद्यादेशनिमित्तस्य सुपः विनाशे पूर्वं त्वादेशः न प्राप्नोत्येव। सुपोधातुप्रातिपदिकयोः इति सामासिकलुकः त्वाद्यादेशनिमित्तस्य सुपः विनाशे पूर्वं त्वादेशः न प्राप्नोत्येव इति दीक्षितरीत्या जातस्य वा त्वाद्यादेशस्य निमित्तस्य सुपः विनाशे त्वादेशस्य निवृत्त्या कैडरीत्या वा त्वत्पुत्रः इत्यत्र त्वाद्यादेशविधानाय सूत्रं चरितार्थम्। एवं सूत्रस्य चारितार्थ्य संभवे तस्य वैयर्थ्यमुक्त्वा ज्ञापकत्वं कथं वा ब्रवीति भाष्यकारः। अतः यदि अकृतयोः पाणिनीयाः इति परिभाषां स्वीकुर्मश्चेत् प्रत्ययोत्तरपदयोश्च इति सूत्रस्य वैयर्थ्यमुक्त्वा परिभाषाज्ञापकत्वकथनं भाष्यकाराणाम् असंगतं स्यात्। अतः अनेन भाष्येण ज्ञायते एषा परिभाषा भाष्य असम्मता इति। तदनन्तरम् अदोजग्दिर्लिप्तिगिति इति सूत्रस्थं भाष्यमपि अस्याः अभावे ज्ञापकं भवति। तत् कथम् इति किञ्चित् परिशीलयामः। तत्र अदोजग्दिर्लिप्तिगिति इति सूत्रस्थं ल्यब्ग्रहणं व्यर्थीभूय अंतरंगानपि विधीन् बहिरंगो ल्यब् बाधते इति परिभाषां ज्ञापयति इति भाष्यकारेण उक्तम्। अदोजग्दिर्लिप्तिगिति इति सूत्रस्य अर्थः एवं वर्तते। ल्यपि तादौ किति च परे अदधातोः जग्धादेशः भवति इति। प्रजग्ध्य इत्युदाहरणम्। प्र इत्युपसर्गपूर्वक अदभक्षणे इति धातोः समानकर्तृकयोः पूर्वकाले इत्यनेन त्वा प्रत्ययः। प्र अद् त्वा इति स्थिते कृदन्तत्वेन उपसर्गस्य कुगतिप्रादयः इत्यनेन प्रादिसमासः तदनन्तरं त्वा प्रत्ययस्य समासे अनैपूर्वेक्तो ल्यपु इत्यनेन ल्यबादेशः। अनेन सूत्रेण अदोजग्दिर्लिप्तिगिति इति सूत्रेण अदधातोः जग्धादेशः। अयम् अनेकाल्त्वात् सर्वादेशत्वेन भवति। त्वान्तस्य कृदन्तत्वेन प्रातिपदिकसंज्ञायां सुप्रत्ययः त्वातोऽसुन् कसुनः इत्यनेन ल्यबन्तस्य अव्ययसंज्ञायां सोः लुक् प्रजग्ध्य इति रूपं भवति। प्रजग्ध्य इति अव्ययं भवति। इदानीं प्रा अद् त्वा इति स्थिते समासे अनैपूर्वेक्तो ल्यपु इत्यनेन ल्यबादेशः प्राप्नोति। अदोजग्धिर्लिप्तिगिति इति सूत्रेण अदधातोः जग्धादेशः प्राप्नोति। तदा ल्यपः पदद्वय संबंधि समासाश्रितत्वेन बहिरंगत्वम् तादि किन्निमित्तकत्वेन जग्धादेशः अंतरंगः भवति। अतः असिद्धं बहिरंगमंतरंगे इति अंतरंग परिभाषया
जग्धादेशे अनन्तरं ल्यपि प्रजग्ध्या इति रूपं भवति। एवं प्रजग्ध्या इति रूपसिद्धौ अदो जग्दिर्ल्यप्तिकिति इति सूत्रे ल्यब्ग्रहणं व्यर्थम्। तल्यब्ग्रहणं व्यर्थीभूय अंतरंगानपि विधीन् बहिरंगो ल्यब्बाधते। अंतरंगानपि विधीन् बहिरंगो ल्यब्बाधते इति परिभाषां ज्ञापयति। ज्ञापितायां तु बहिरंगोऽपि ल्यपु पूर्वं प्रवर्तते। अतः तादिकित् परकत्वाभावात् जग्धादेशः न प्राप्नोति। तज्जग्धादेश विधानार्थं ल्यब्ग्रहणं स्वांसे चरितार्थं भवति इत्युक्तम्। आकृतवयोः परिभाषायाः स्वीकारे भाविनि ल्यप तादिकित् प्रत्ययस्य विनाशः भविष्यति इति पूर्वम् अत्र ल्यबादेशः न प्राप्नोत्येव। ल्यबादेशस्य अप्राप्त्या जातस्य वा तादिकिन्निमित्तस्य जग्धादेशस्य ल्यप तादिप्रत्यये विनाशे जातस्य जग्धादेशस्य निवृत्तिः भवति इति कैयटरीत्या वा तत्र जग्धादेश एव न भवति। अतः ल्यपि परे जग्धादेश विधानार्थं सूत्रस्य आवश्यकत्वेन तस्य वैयर्थ्यमुक्त्वा अंतरंगानपि इति परिभाषायाः ज्ञापकत्वकथनं भाष्यकाराणाम् असंगतं स्यात्। इत्थं द्वाभ्यां भाष्याभ्यां ज्ञायते एषा परिभाषा नास्ति इति। इतः परं भाष्ये अस्याः परिभाषायाः अनाश्रयणमस्ति इत्यपि प्रतिपाद्यते। भाष्यकारैः एतदानुपूर्वीकतया नाम अकृतयोः पाणिनीयाः इति आनुपूर्वीकतया अथवा निमित्तापाये नैमित्तिकस्याप्यपायः इति आनुपूर्वीरूपेण वा क्वापि नोक्तं भाष्यकारेण। अतः एषा भाष्य असम्मता अस्ति। अत्र च प्रमाणम् असिद्धवदत्राभात् इति सूत्रस्थं कैयटवचनमेव। तत्र कैयटः एवं लिखितवान् निमित्तापाये नैमित्तिकस्याप्यपायः इति परिभाषायाः भाष्यकृता अनाश्रयणात् इति। अतः अनेन ज्ञायते एषा परिभाषा सुतरां भाष्यकाराणां दृष्टौ नास्त्येव इति। अत्र तर्हि परिभाषायाः अस्वीकारे क्वचित् दोषः प्राप्नोति इति तद्दोषम् अपि परिहर्तुं ग्रन्थकारः एवं तत्र लिखितवान्। प्राचीनाः इमां परिभाषां स्वीकृत्य हरिर्गच्छति इति रूपं साधयन्ति। हरिर्गच्छति इति रूपं साधयन्ति। तत्र पदसंस्कारपक्षे हरिसु इति स्थिते सस्य ससजुषोरुः इच्छनेन ऋत्वं तस्य खर्वसानयोर्विसर्जनीयः इच्छनेन विसर्गः। विसर्गे अस्ति हरिः इति भवति। अत्र भाविनी पदान्तरसम्बन्धे सति विसर्गस्य निमित्तम् अवसानत्वं नश्यति इति विचिन्त्य पूर्वमेव विसर्गं न कुर्वन्ति दीक्षितप्रमुखाः। कृतस्यापि विसर्गस्य गच्छति इति पदेन योगे निमित्तस्य अवसानस्य नाशात् नैमित्तिकस्य विसर्गस्य निवृत्तौ हरिर्गच्छति इति प्रयोगः भवति इति कैयटादयः मन्यन्ते। ग्रन्थकर्ता तावत् एवं वदति हरिर्गच्छति इत्यादि स्थलेषु पदसंबंधि विसर्ग विषये पदसंस्कार पक्षः न स्वीक्रियते। पदांतर संबद्ध
पदसम्बन्धिविसर्गविषये पदसंस्कारपक्षः न स्वीक्रियते, किन्तु तादृशेषु स्थलेषु वाक्यसंस्कारपक्ष एव। अतः हरिः इति रूपं संसाध्य ततः गच्छति इति पदेन योगे हरिः गच्छति इत्येव रूपं भवति इति ग्रन्थकर्तुः आशयः। इत्थञ्च अकृतयोः पाणिनीयाः इति परिभाषा तु ग्रन्थकाररीत्या नास्त्येव। दीक्षितोक्तार्थो वा भवतु कैयटोक्तार्थो वा भवतु तत् केवलं सामान्यरूपेण बालकानां कृते प्रदर्शयितुमेव। वस्तुतः एषा परिभाषा भाष्यसम्मता नास्ति। अतः इमां परिभाषां स्वीकृत्य शास्त्रे कुत्रापि लक्ष्यसंस्कारः न कर्तव्यः इति ग्रन्थकर्तुः आशयः।